सुचेतुना स्वस्तये स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणमस्तये स्वस्तय आदित्यासो भवन्तु नः स्वस्तये देवा अमन्त्रभव स्वस्तये स्वस्ति नो रुद्रः पाद्मोऽहसः स्वस्ति मित्रावरुणा स्वस्ति मध्यरेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो आदिदेवते स्वस्ति मन्दामनुषे संतोष प्रियमभिपादस्यान्नदेवयवामदन्ते उरुक्रमस्य सहि बन्धुरित्ता कृष्णा पदे विष्णुस्तव देवीर्याय प्रधानमेन स्वदिक्षयन्ति भुवनानि विश्वा वयोमाश्रया धनुवाधानरते त्वमन्वश्रवन्ति विद्मनयसे पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवे मेषयेता क्षेत्राय विश्वमनुषे दशस्यन् कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् वेङ्कटरमण गोविन्द गोविन्द నమ్మకం పేదల సమ్మతం అదిగో చంద్రన్న ఆగమనం ప్రగతి ప్రభంజనం జగతి విరాజనం అదిగో వస్తుంది తెలుగు తేజం జయ హో